ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। ॐ महालक्ष्मी नमोऽस्तुते। वन्दे वन्दारुमन्दारमिन्दिरानन्दकन्दलम् अमन्दानन्दसन्दोहबन्धुरं सिन्धुराननम्। अंगं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुग्धा मुहुर्विदधति वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायाः। कालाम्बुधाळिललितो रसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गने वा मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनायाः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावळीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायाः। प्राप्तं पदं प्रदमत खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाधिनि मन्मथेन मय्यापतेत्तदिह मन्धरमीक्षणार्धं मन्दारसञ्चमकरालय कन्यकायाः। दद्यद्दयानुपवनो द्रविणाम्बुधारा अस्मिन्न किञ्चिन विहङ्गसि सौविषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्भुवाहाः। इष्टाविशिष्टमतयोऽपि ययादयार्द्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करवीष्टरायाः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नाळीकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु साङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसिस्थितायै नमोऽस्तु लक्ष्मै कमलालयायै नमोऽस्तु दामोदरवल्लभायै।
नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचिनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे सरसिजनिलये सरोजहस्ते धवळतमाङ्कुशगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम् दिग्हस्तिभिः कनककुम्भमुखावसृष्टा स्रर्वाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनादगृहिणीम् अमृताब्धिपुत्रीम् कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरपाङ्गैः अवलोकय मामकिञ्चनानां प्रथमं पात्रमकृत्रिमं दयायाः बिल्वाटवी मध्यलसः सरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीम् कमलासनपाणिना ललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमार्जय माता रङ्घ्रिणाते धनिकद्वारा निवासदुःखदोग्ध्रीम् अम्भोरुहं जन्मगृहं भवत्याः वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम् स्तुवन्ति ये स्तुतिभिः रमोभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिकगुरुतरभाग्यभाजिनो भवन्ति ते भुवि बुधभाविताशयाः सुवर्णधारास्तोत्रं यच्छङ्कराचार्यनिर्मितं त्रिसन्ध्यः पठेन्नित्यं सकुबेरसमो भवेत् इति श्रीमत्शङ्कराचार्यप्रणीतं बगु कनकधारास्तोत्रं सम्पूर्णम्।